स्तौमि मित्रावरुणानाथितो जो हविमितौ नो मुञ्जतमागतः वायोः सवितुर्विदधानि मन्महे यावात् मन्वद्विभृतो यौ च रक्षतः यौ विश्वस्य परिभूव भूवतु स्तौ नो मुञ्जतमागतः उपश्रेष्ठान आशिषो देवयोर्धर्मे अस्थिरन् स्तौमि वायुगोसभितारन्नाथितो जो हवीभितौ नो मुञ्जतमागसः रथीतमौ रथीनामह्व ऊतये शुभङ्गमिष्ठौ सुयमेभिरश्वैः ययोर्वान् देवौ देवेष्वनिशितमो यस्तौ नो मुञ्जतमागसः यदयातं वहतुगो सूर्याय स्त्रिचक्रेण सगुंसदमिच्छमानौ सौमि देवावश्विनौ नाथितो जो हवीमितौ नो मुञ्जतमागसः मरुतां मन्वे अधिनो ब्रुवन्तु प्रेमां वाचं विश्वामवन्तु विश्वे आशो नहु मे सुयमानोतये ते नो मुञ्जन्वेन सह तिग्ममायुधं वीडितगोधः स्मद्दिव्यगोशर्धः पृतनासु जिष्णो स्तौमि देवान् मरुतो नाथितो जो हवीमितेनो मुञ्जन्वेन सह देवानां मन्वे अधिनो ब्रुवन्तु प्रेमां वाचं विश्वामवन्तु विश्वे आशो नहु मे सुयमानोतये तेनो मुञ्जन्वेन सह यदिदं माभिशोचति पौरुषेयेण दैव्येन स्तौमि विश्वान् देवान्नाथितो जो हवीमितेनो मुञ्चन्त्वेन सह अनुनोद्यानुमतिरन्विदनुमते त्वं वैश्वानरो न ऊत्या पृष्टो दिवि ये अप्रथेताममितेभिरोजोभिर्ये प्रतिष्ठे भवतां वसूनाम् सौमित्या वा पृथिवीनाथितो जो हवीमितेनो मुञ्जतमगुहसः उर्वीरोदसी वरिवः कृणोतं क्षेत्रस्य पत्नी अधिनो ब्रूयातम् सौमित्या वा पृथिवीनाथितो जो हवीमितेनो मुञ्जतमगुहसः यत्ते वयं पुरुषद्राय विष्ठा विद्वागोंसश्च कृमागच्छनागः कृधि स्वस्मागो अदितेरनागाव्येनागोंसि शिश्रथो विश्वगग्ने यथा हतद्वसवो गौर्यञ्जित्पतिशितामुञ्जताय यत्राः एवा त्वमस्मत्प्रमुञ्चाव्यगंह प्रातार्यज्ञे प्रतरान्नायुः यो वैताम् ब्रह्मणो वेदा अमृतेनामृताम्बुरीम् तस्मै ब्रह्मज ब्रह्मज आयुः कीर्तिम् प्रजां ददुः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। Rama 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 Shri Rama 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 Shri Rama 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 Jaya Jaya Rama
ಹರೇ ಶ್ರೀನಿವಾಸ.
ya.